सर्वमङ्गलमङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते। अथ नवमोऽध्यायः। परीक्षिदुवाच कामार्तः स मुनिर्गत्वा रुरुसुप्तो निजाश्रमे पिता पप्रच्छ दीनं तं किं रुरो विमना असि स तमाकादिकामार्तः स्थूलकेशस्य चाश्रमे कन्या प्रमद्वरा नाम सा मे भार्या भवेदिति स गत्वा प्रमिदस्तूर्णं स्थूलकेशं महामुनिं प्रमुह्य सुमुखं कृत्वा ययाचेतां वराननां ददौ वाजं स्थूलकेशः प्रदास्यामि शुभेहनी विवाहार्थं च संभारं रजयामास तुर्वणे प्रमदिस्थूलकेशश्च विवाहार्थं समुद्यतौ बभुवतुर्महात्मनौ समीपस्थौ तपोवने तस्मिन्नवसारे कन्या रममाणो गृहाङ्गणे प्रसुप्तं पन्नगं पादेन स्पृशच्चारुलोचनां दष्टा तु पन्नगेनाथ सा ममारवराङ्गना कोलाहलस्तदा जादो मृदङ्गान् दृष्ट्वा प्रमद्वरां मिलिदा मुनयः सर्वे चुक्रुषु शोकसंयुताः भूमौ तां पतितां दृष्ट्वा पिता तस्यादिदुःखितः रुरोद विगतप्राणं दीप्यमानां सुतेजसा रुरुश्रुत्वा तदा क्रन्दन् दर्शनार्थं समागतः ददर्श पतितां तत्र सजीवामिव कामिनीं रुदन्तं स्थूलकेशं च दृष्ट्वा ननृषितसत्तमान् रुरुस्थानात् बहिर्गत्वा रुरोदविहरहाकुलः अहो दैवेन सर्पायं प्रेक्षितः परमाद्भुतः मम शर्म विघाताय दुःखहेतुरयं किल किं करोमि क्व गच्छामि मृता मे प्राणवल्लभा न वै जीवितुमिच्छामि वियुक्तप्रियया नया नालिङ्गिता वरारोह न मया चुम्बिता मुखे न पाणिग्रहणं प्राप्तं मन्दभागेन सर्वदा लाजहोमस्तदा चाग्नौ न कृतस्त्वनया सख मानुष्यं दिगितं कामं गच्छन्द्वद्य ममासभः दुःखितस्य न वा मृत्युर्वाञ्छितः समुपैतिः सुगं तर्हि कथं दिव्यम् आप्यते भुवि वाञ्छितं प्रपतामि हृदे घोरे पावगे प्रपत्यामहं विषन्मद्मिगळे पाशं कृत्वा प्राणां त्यजाम्यहं विलप्यवं रुरुस्तत्र विचार्य मनसा पुनः उपायं चिन्तयामास स्थितस्तस्मिन्नदीतटे मरणात् किं फलं मे स्यात् आत्महत्या दुरत्यया दुःखितश्च पिता मे स्यात् जननी चाति दुःखिता दैवस्तुष्टो भवेत् कामं दृष्ट्वा मां त्यक्तजीवितं सर्वप्रमुदितश्च स्यात् मक्षयेनात्र संशयः उपकारप्रियाया कः परलोके भवेदपि मृदे मय्यात्मघातेन विरहात् पीडितेऽपि च परलोके प्रियः सापि न मे साध्यात्मघातिनः एतदर्थं मृदे दोषा मयि नैवामृते पुनः विमृश्यैवं रुरुस्तत्र स्नात्वा सम्यक् शुचिस्थितः अब्रवीद्वचनं कृत्वा जलं पाणावसौ मुनिः यन्मया सुकृतं किञ्चित् कृतं देवार्चनादिकम् गुरुवः पूजिता भक्त्या हुदं जप्तं तपः कृतम् अधीतास्त्वखिला वेदा गायत्री संस्कृता यदि रविराराधितस्तेन सञ्जीवतु मम प्रिया यदि जीवेन मे कान्दा त्यजे प्राणानहं ततः इत्युक्त्वा तज्जलं भूमौ चिक्षेपाराध्य देवताः राजोवाच एवं विलपतस्तस्य भार्यया दुःखितस्य च देवदूतस्तदा भेत्य वाक्यमाकर्जुरुं ततः देवदूत उवाच माकार्षी साहसं ब्रह्मन् कथं जीवे मृतप्रिया गदायुरेश शुश्रोणि गन्धर्वाप्सरसो सुताम् अन्यां कामय चार्वङ्गीं मृतेयं चाविवाहिता किं रोदिषि सुदुर्बुद्धे का प्रीतिस्तेन या सख
रुरुरुवाच देवदूतन चान्यां वै वरिष्याम्यहमङ्गनां यदि जीवेन जीवेद्वा मर्तव्यं चाधुना मया राजोवाच विदित्वेदि हठं तस्य देवदूतो मुदान्वितः उवाच वचनं तथ्यं सत्यं चादिमनोहरम् उभायं शृणु विप्रेन्द्र विहितं यत्सुरैः पुरा आयुषोर्धप्रदानेन जीवयाशु प्रमद्वरां रुरुरुवाच आयुषोर्धं प्रयच्छामि कन्यायै नात्र संशयः अद्य प्रत्यावृतप्राणा प्रोतिष्ठतु मम प्रिया विश्वावस्तु ददा तत्र विमानेन समागतः ज्ञात्वा पुत्रीं मृदां चासु स्वर्गलोकात् प्रमद्वराम् तदो गन्धर्वराजश्च देवदूतश्च सत्तमः धर्मराजमुपेत्येदं वचनं प्रत्यभाषदां धर्मराजरुरो पत्नी सुधा विश्वावसोस्तदा सुधा प्रमद्वरा कन्या दष्टा दर्पेण सार्जुना सारुरोरायुरोषोर्धेन मर्तुकामस्य सूर्यज समुतिष्ठतु तन्वङ्गी व्रतचर्या प्रभावतः धर्म उवाच विश्ववसुसुतां कन्यां देवदूतयदीचसि उत्तिष्ठत्वायुषोर्धेन रुरुं गत्वा त्वमर्पय राजोवाच एवमुक्तस्तदो गत्वा जीवयित्वा प्रमद्वरां रुरो समर्पयामास देवदूतस्त्वरान्वितः तदशुभेऽग्निविधिना रुरूणापि विवाहिता इत्थम्बोपाययोगेन मृदाप्युजीविता तदा उभायस्तु प्रकर्तव्यः सर्वदा शास्त्रसम्मतः मणिमन्त्रौषधीभिश्च विविधवत् प्राणरक्षणे इत्युक्त्वा सजीवान् राजा कल्पयित्वा सुरक्षकान् कारयित्वा प्रसादं सप्तभूमिकमुत्तमम् आरुरोकोतरासूनुः सजीवैः सह तल्क्षणम् मणिमन्त्रधराशूराः स्थापितास्तत्र रक्षणे प्रेषयामास भूपालो मुनिं गौरमुखं ततः प्रसादार्थं सेवकस्य क्षमस्वेदि पुनः पुनः ब्राह्मणान् सिद्धमन्त्रज्ञान् रक्षणार्थमिदस्ततः मन्त्रिपुत्रस्थितस्तत्र स्थापयामास दन्दिनः न कश्चिदारुहे तत्र प्रासादे चाधिरक्षिते वातोऽपि न चरे तत्र प्रवेशे विनिवार्यते भक्ष्यभोज्यादिकं राजा तत्रस्तश्चकारसख स्नानसन्ध्यादिकं कर्म तत्रैव विनिर्वर्त्य च राजकार्याणि सर्वाणि तत्रस्तश्चाकरोऽन्यपः मन्त्रिभिः सह सम्रन्द्य गणयान् दिवसानपि कश्चिश्च कश्यपो नाम ब्राह्मणो मन्त्रिसत्तमः शुश्राव च तदा शापं प्राप्तं राज्ञा महात्मना सधनार्ती द्विजश्रेष्ठः कश्यपः समचिन्तयत् व्रजामि तत्र यत्रास्ते सप्तो राजा द्विजेनः इति कृत्वा मदिं विप्रः स्वगृहाग्निस्यसृदपदि कश्यपो मन्त्रविद्विद्वान् धनार्ती मुनिसत्तमः श्रीधृ इति श्रीदेवी भागवते द्वितीयस्कन्धे नवमोऽध्यायः सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द थैंक यू।